वन्दे वन्दारुमन्दारं इन्दिरानन्दकन्दलम् अमन्दानन्दसन्दोहं बन्धुरं सिन्धुरानम् अङ्गं हरेः भृङ्गाङ्गने भृङ्गाङ्गनेवलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुरारेः प्रेमत्रपा प्रणिहितानि कथागतानि मालादृशोर्मधुकरीव महोत्पलेय सा मे श्रियन्ति सतुसागरसम्भवायाः आ मेलिताक्षमतिगम्य मुदा न्दमनिशमनङ्गतन्त्रम् आकेकरस्थितकनीकपक्ष्मनेत्रं भूत्यै भवेन्म भुजङ्गशयाङ्गनाय बाह्वन्तरे मधुजितश्रितकौस्तुभेय हारावळीव विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे ललितो रसिकैटभारे धाराधरे स्फुरति यातटिदङ्गने वा मातुः समस्तजगतां महनीयमूर्तिः भद्राणि भद्राणि दिशतु भार्गवनन्दनाय प्राप्तं पदं प्रदमतः खलु यत्प्रभावात् माङ्गल्यभाजिमधुमाधिनि मन्मधेन मय्यापतेह मन्दरमिक्षणार्थं मन्दालसं चमकरालय कन्यकायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं रविद्विषोऽपि ईशन्निषीद तु मयि क्षणमीक्षणार्थम् इन्दीवरोदर सहोदर निन्दिरायाः इष्टाविशिष्टमतयोति यया धयाधकृष्ट्या त्रिविष्टप्रपदं सुलभं लभन्ते पुष्टिं कृषिश्राम पुष्करविष्टरायाः दध्यादयानुपवनो द्रविणाम्बुधारा अस्मिन्न किञ्चन विहङ्गसि सौविशन्ये दुष्कर्म खर्म अस्मिन्न किञ्चन विहङ्गसि संविशन्ने दुष्कर्मखर्ममपनीयचिराय दूरं नारायणप्रणयिनी नयनाम्बुवाहः गीर्देवति गरुडध्वजसुन्दरीति शाकम्बरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रणयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरुस्तरु यै श्रुत्यै नमोऽस्तु सुभकर्मफलप्रसूव्यै रत्यै नमोऽस्तु रमणीयगुणार्नवायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै शक्त्यै नमोऽस्तु सतपत्रनिकेतनायै नमोस्तु नाली कनिकानुनायै नमोस्तु दुदी जन्मभूम्यै नमोस्तु सोमामृतसोदरायै नमोस्तु वल्लभायै नमोस्तु देव्यै भृगुनन्दनाय नमोस्तु विष्णुरुरसुस्थितायै नमोऽस्तु देवादि दयापरायै नमोस्तु शार्गायुध वल्लभायै नमोस्तु हेमामुजपीठिकायै नमोस्तु भूमण्डलनायिकायै नमोस्तु देवादिदयापरायै नमोस्तु शार्गायुध नमोस्तु देव्यै भृगुनन्दनायै नमोस्तु विष्णोरु नमोस्तु लक्ष्मी कमलालयायै नमोस्तु वल्लभायै नमोस्तु कान्त्यै कमलेक्षणायै नमोस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिविरचितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षी त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मन्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोतिवचनागमानसैः त्वां बुरारि हृदयेश्वरी जे सरसिजनिलये सरोजहस्ते धमळतरां शुकगन्धमान्यशोभे भगवति हरिवल्लभे मनोग्नि त्रिभुवन मह्यम् कनककुम्भमुखावसृष्टा स्वर्वाहिनी विमलचारुचलकृताङ्गी प्रातर्नमामि जगतां जननीमशेषलोकाधिनादगृहिणीम् अमृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनानां प्रथमं पात्रमकृत्रिमं दया सुवन्ति 예수रि स्तुतिभिर्मे बिरन्वहम त्रयिमये त्रिबुवना मातरं ब्रह्मा गुणाधिक गुरुतर भाग्यभागिना भवन्तिते भुविपुदभाविताशयः इति श्री मसंकराचार्य विरचित कनकाधारा सम्पूर्णम् Thank you. Mm -hmm.